हरिओम सर्वेभ्यो नमो नमः। वाचन श्रृंखला में आज आप शिवराज विजय, जो कि ऐतिहासिक उपन्यास है, इसका वाचन श्रवण करेंगे। आपके परीक्षा के पाठ्यक्रम में भी है। इसका मंगलाचरण देखेंगे, जो कि भागवत महापुराण से लिया गया है। विष्णोः माया भगवती यया सम्मोहितं जगत हिंस्रः स्वपापेन विहिंसितः खलः साधु समत्वेन भयाद् विमुच्यते। 10वें स्कंध के पहले अध्याय का 25 नंबर का ऊपर वाला लाइन है, विष्णु माया भगवती यया सम्मोहितम जगत। और 10वें स्कंध के 7वें अध्याय का 31 नंबर का श्लोक जो है, नीचे वाली पंक्ति है, हिंस्रः स्वपापेन विहिंसितः खलः साधु समत्वेन भयाद् विमुच्यते। तो इसका तात्पर्य यह है कि विष्णु की जो माया भगवती हैं, यया जिनके द्वारा संपूर्ण जगत को सम्मोहित करके रखा गया है। और नीचे वाली पंक्ति का तात्पर्य है कि हिंस्रः स्वपापेन विहिंसितः खलः साधु समत्वेन भयाद् विमुच्यते। तो जो खल होता है वह खलः हिंस्रः स्वपापेन विहिंसितः, जो दुष्ट है वह हिंसा करेगा, और जो हिंस्रः है वह अपने ही पाप से क्या हो जाएगा, नष्ट हो जाएगा। और साधु जो सज्जन है वह समत्वेन भयाद् विमुच्यते, वह जो है क्षमता की भावना रखते हुए संपूर्ण भय से जो है क्या हो जाएगा, मुक्ति प्राप्त कर लेगा। तो साधु समत्वेन भयाद् विमुच्यते और खलः स्वपापेन विहिंसितः, दुष्ट जो होता है वह अपने ही पाप से क्या होता है, नष्ट हो जाता है। इस तरह से यह मंगलाचरण था, जो कि भागवत महापुराण से लिया गया है। आगे आप वाचन श्रवण करेंगे। अंबिका दत्त व्यास जी की जो है यह ऐतिहासिक उपन्यास है, और आप प्रथम विराम में जो है प्रथम निश्वास का जो है आप वाचन जो है श्रवण करेंगे। अरुण एष प्रकाशः पूर्वस्यां भगवतो मरीचि मालिनः एष भगवान् मणिः आकाशमण्डलस्य चक्रवर्ती खेचरचक्रस्य कुण्डलमाखण्डलदिशः दीपको ब्रह्माण्डभाण्डस्य प्रेयान् पुण्डरीकपटलस्य शोकविमोकः कोकलोकस्य अवलम्बोरोलम्बकदम्बस्य सूत्रधारः सर्वव्यवहारस्य इनश्च दिनस्य अयम् एव अहोरात्रं जनयति अयम् एव वत्सरं द्वादशु भागेषु विभनक्ति अयम् एव कारणं षणां ऋतूनाम् एष एवाङ्गीकरोति उत्तरं दक्षिणं चायनम् एनेनैव सम्पादिता युगभेदाः एनेनैव कृताः कल्पभेदाः एनम् एव आश्रित्य भवति परमेष्ठिनः परार्धसंख्या असौ एव चरकर्ति बर्भर्ति जरहर्ति च जगत् वेदा एतस्यैव वन्दिनः गायत्री अमुम् एव गायति ब्रह्मनिष्ठा ब्राह्मणाः अमुम् एव अहरः उपतिष्ठन्ते धन्य एष कुलमूलं श्रीरामचन्द्रस्य प्रणम्य एष विश्वेषाम् इति उद्देश्यन्तं भास्वन्तं प्रणमन् निजपर्णकुटीरात् निश्चक्रां कश्चित् गुरुसेवनपटुः विप्रवटुः अहो चिररात्राय सुप्तोऽहं स्वप्नजालपरतन्त्रेणैव महान् पुण्यमयः समयो अतिवाहितः सन्ध्योपासन समयो अस्मद्गुरुचरणानां तत्सपदि अवचिनोमि कुसुमानि इति चिन्तयन् कदलीदलम् एकम् आकुञ्च्य तृणसकलैः सन्धाय पुटकं विधाय पुष्प अवचयं कर्तुम् आरेभे। बटुः असौ आकृत्या सुन्दरः वर्णेन गौरः जटाभिः ब्रह्मचारी वयसा 16 वर्षदेशीयः कम्बुकण्ठः आयतललाटः सुबाहुः विशाललोचनश्चासीत्। कदलीदलकुञ्जायितस्य एतत् कुटीरस्य समन्तात् पुष्पवाटिका पूर्वतः परं पवित्रपानीयं परसहस्रपुण्डरीकपटलपरिलसितं पतत्रिकुलकूजितं पूजितं पयः पूरितं सर आसीत्। दक्षिणतश्चैको निर्झर झरझर ध्वनित दिगंतरः फल पटलास्वाद चपलित चंचु पतंग कुल क्रमणाधिक बिनत शाख शाखि समूह व्याप्तः सुंदर कंदरः पर्वतखंडः आसीत्। यावद एष ब्रह्मचारी वटुः अलिपुञ्जम् उद्धूय कुसुमकोरकान् अवचिनोति तावद तस्यैव सतीर्थो अपरस्तत्समानवयाः कस्तूरिकारेणुरूसित इव श्यामः चञ्चर्चितभालः कर्पूरागुरुचोदचूरित वक्षो बाहुदण्डः सुगन्धपटलैः उन्निद्रयन् इव निद्रामन्थराणि कोरकनिकूरम्ब कान्तरालसुप्तानि मिलिन्दवृन्दानि झटति इति समुपसृत्य निवारयन् गौरवटुम् एवम् अवादीत्। अलम्भो अलम मयैव, मया है और एव है, मयैव बना दीजिएगा, वृद्धि संधि कर दीजिएगा। अलम्भो अलम मयैव पूर्वम अवचितानि कुसुमानि त्वं तु चिरं रात्रौ अजागरिः इति क्षिप्रं नोत्थापितः गुरुचरणा अत्र तडागतटे संध्याम
सते संस्थापिता मया निखिला सामग्री तेषां समीपे यां च सप्तवर्षकल्पां यावनत्रासेन निःशब्दं रुदतीं परमसुन्दरीं कलितमानवदेहाम् इव सरस्वतीं शान्तमयन् मरन्दमधुरा अपहपाययन् कन्दखण्डानि भोजयन् त्वं त्रिया माया यामत्रयम् अनैसिः सा इयम् अधुना स्वपिति उद्बुद्ध्य च पुनस्तथैव रोदिष्यति तत्परिमार्गणीयानि एतस्याः पितरौ गृहं च इति संश्रुत्य उष्णं निःश्वस्य यावत् सोऽपि किञ्चित् वक्तुम् ईयेष तावद् अकस्मात् पर्वतशिखरे नीपपात उभयोः दृष्टिः। तस्मिन् पर्वते आसीत् एको महान् कन्दरः तस्मिन् एव महामुनिः एकः समाधौ तिष्ठति स्म। कदा स समाधिम् अङ्गीकृतवान् इति कोऽपि न वेति। वा है इति है कोऽपि न वेति। हम कदा स समाधिम अंगीकृतवान इति न हलंत रहेगा, इति रहेगा, मिला दीजिएगा। कदा स समाधिम अंगीकृतवान इति कोऽपि न वेत्ति, वेत्ति क्रियापद है। ग्रामणी ग्रामीण ग्रामाः समागत्य मध्ये मध्ये तं पूजयन्ति प्रणमन्ति स्तुवन्ति च तं केचित् कपिल इति अपरे लोमस इति इतरे जैगिसभ्य इति अन्ये च मारकण्डे इति विश्वसन्ति स्म। स एवं अधुना शिखराद अवतरन् ब्रह्मचारी वटुभ्याम् अदर्शि। अहो प्रबुद्धो मुनिः अहो प्रबुद्धो मुनिः इति एव आगच्छति सत्कार्योऽयम् इति तौ सम्भ्रान्तौ बभूवतुः। अथ सम्मापित संध्यावन्दनादिक्रिये समायाते गुरौ तदाज्ञया नित्यनियम संपादनाय प्रयाते गौरवटौ छात्रगण सहकारेण प्रस्तुतासु च स्वागत सामग्रीषु इति आगम्यतां सनाथ्यताम् एष आश्रमः इति। सप्रणामम् अभिगम्य बदत्सु निखिलेषु योगिराज आगत्य तन्निर्दिष्ट काष्ठपीठं भास्वान्नियोदयगिरिम् आरुरोह उपाविशच्च। तस्मिन् पूज्यमाने योगिराज उत्थित इति आयात इति च आकर्ण्य कर्ण परंपरया बहवो जनाः परितः स्थिताः। सुगठितं शरीरं सान्द्रां जटां विशालानि अङ्गानि अङ्गारप्रतिमे नयने मधुरां गम्भीरां च वाचं वर्णयन्तश्चकिता इव सञ्जाताः। अथ योगिराजं सम्पूज्य यावद् ईहितं किमपि आलपयितुं तावत् कुटिराद् अश्रूयत तस्या एव बालिकायाः सकरुण रोदनं। ततः किमिति कुतीति केयम् इति कथम् इति पृच्छापरवशे योगिराजे ब्रह्मचारी गुरुणा बालिकां सान्त्वयितुं शाम्बटुम् आदिश्य कथितं। भगवन् श्रूयतां यदि कुतूहलं ह्यः सम्पादित सायन्तन कृत्ये अत्रैव कुशास्तरणम् अधिष्ठिते मयि परितः समासीनेषु छात्रवर्गेषु धीर समीर स्पर्शेन मन्दमन्दमान्दोल्यमानासु व्रततीषु समुदिते यामिनी कामिनी चन्दनबिन्दौ इव इन्दौ कौमुदी कपटेन सुधाधाराम् इव वर्षति गगने अस्मिन् इति वार्तां शुश्रूषुषु इव मौनम् आकलयत्सु पतगकुलेषु कैरवविकासहर्षप्रकाशमुखरेषु चञ्चरिकेषु अस्पष्टाक्षरं कम्प्यमान निःश्वासं सलथ्यकण्ठं घर्घरित्स्वनं चित्कारमात्रं दीनतामयम् अत्यवधानश्रव्यत्वात् अनुमितद अविष्ठतं क्रन्दनम् अश्रौषम्। तत्क्षणम् एव च कुत इदं किम इदम् इति दृश्यतां ज्ञायताम् इत्यादिश्य छात्रेषु विसृष्टेषु क्षणानन्तरं छात्रेण एकेन भयभीता सवेगम् अत्युष्णं दीर्घं निःश्वसति। मृगीव व्याघ्रा आघ्राता अश्रुप्रवाहैः स्नाता सवेपथु कन्यकैका अंके निधाय। कन्यका हाँ और एका तो कन्यकैका अंके निधाय समानीता चिरान, हाँ चिर शब्द है और अन्वेषण शब्द है। तो चिरान्वेषणेन अपि च तस्याः सहचरो वा न प्राप्तः। ताम च चंद्रकलेव निर्मितां नवनीतेन इव रचितां मृणालगौरीं
कोरकाग्रदतिं सक्षोभं रुदतिम् अवलोक्य अस्माभिः अपि न पारितुं निरोद्धुं नयनवाष्पाणि। अथ कन्यके मा भैषि पुत्री त्वां मातुः समीपे प्रापयिष्यामः दुहितः खेदं मा वह भगवती भुङ्क्ष्व किञ्चित् पिबपयः एते तव भ्रातरः यथ कथयिष्यसि तदेव करिष्यामः मा स्मरोदनैः प्राणान् संशयपदिम् आरोपयः मा स्म कोमलमिदं शरीरं शोकज्वालावलीढं कारसिः इति सहस्रधा बोधनेन कथमपि सम्बुद्धा किञ्चित् दुग्धं पीतवती ततश्च मया क्रोडे उपविश्य बालिके कथय क्व ते पितरौ कथम एतस्मिन् आश्रम प्रान्ते समायाता किन्ते कष्टं कथम अरोधिः किं वाञ्छसि किं कुर्मः इति पृष्टा मुग्धतया अपरिकलितवाक्पटवा भयेन विशिथिलवचनविन्यासाः लज्जया अतिमन्दस्वरा शोकेन रुद्धकण्ठा चकितचकितेव कथम अपि अबोधयद अस्मान् यद एषा अस्मिन्नेदीयस्यैव ग्रामे वसतः कस्यापि ब्राह्मणस्य तनया अस्ति। एनां च सुन्दरीम् आकल्य कोऽपि यवनतनयः नदीतटान् मातुर्हस्ताद् आच्छिद्य क्रन्दतीं नीत्वा अपससार। ततः कश्चित् अध्वानम् अतिक्रम्य यावद् असिधेनुकां सन्दर्श्य विभीषिकया अस्याः क्रन्दनकोलाहलं शमयितुम् ईयेष तावत् अकस्मात् कोऽपि कालकम्बल इव भल्लुको वनान्ताद् उपजगाम। दृष्ट्वैव यवनतनयो असौ तत्रैव त्यक्त्वा कन्यकाम् इमां साल्मलीतरुम् एकम् आरुरोह। विप्रतनया चय्यं पलाशि श्रेण्यां प्रविश्य गुणाक्षरन्यायेन इत्येव समायाता यावद्भयेन पुनारोदितुम् आरब्धवती तावत् अस्मच्छात्रेण एव आनीतेति। तदा कर्ण्यकोपज्वालाज्वलित इव योगी प्रोवाच विक्रमराज्येऽपि कथम् एष्पातकमयो दुराचाराणाम् उपद्रवः। ततः स उवाच महात्मन् क्वाधुना विक्रमराज्यं वीरविक्रमस्य तु भारतभुवं विरह्य गतस्य वर्षाणां 17 व्यतीतानि क्वाधुना मन्दिरे मन्दिरे जयध्वनिः क्व सम्प्रति तीर्थे तीर्थे घण्टानादः क्वद्यापि मठे मठे वेदघोषः अद्य हि वेदा विच्छिद्य वीथीषु विक्षिप्यन्ते धर्मशास्त्राणि उद्धूय धूमध्वजेषु धमायन्ते पुराणानि पृष्ट्वा पानीयेषु पात्यन्ते भाष्याणि भ्रंसयित्वा भ्राष्ट्रेषु भर्जयन्ते क्वचित् मन्दिराणि भिद्यन्ते क्वचित् तुलसीवनानि छिद्यन्ते क्वचित् दारा अपह्रियन्ते क्वचित् धनानि लुठ्यन्ते क्वचित् आर्द्रनादाः क्वचित् रुधिरधाराः क्वचित् अग्निदाः क्वचित् गृहनिपातः इत्येव श्रूयते अवलोक्यते च परितः। तथा कर्णदुःखितः चकितश्च योगीराड् उवाच कथम् एतद् ह्यः एव पर्वतीयशकान् विनिर्जित्य महता जयघोषेण स्वराजधानीम् आयातः श्रीमान् आदित्यपदलाञ्छनो वीरविक्रमः अद्यापि तद्विजयपताका मम चक्षुषो अग्रतः इव समुद्धूयन्ति। अधुनापि तेषां पटः गोमुखादीनां निनादः कर्णशुष्कुलिं पूरयतीव। तत् कथम् अद्य वर्षाणां 17 शतकानि व्यतीतानि इति। तथा सर्वेषु स्तब्धेषु चकितेषु च ब्रह्मचारी गुरुणा प्रणम्य कथितं भगवन् बद्धसिद्धासनैः निर्धनैः श्वासैः प्रबोधितकुण्डलिनीकैः विजितदशेन्द्रियैः अनाहतनाद तन्तुम् अवलम्ब्य आज्ञाचक्रं संस्पृश्य चन्द्रमण्डलं भित्त्वा तेजपुञ्जम् अविगण्य सहस्रदलकमलस्यान्तः प्रविश्य परमात्मानं साक्षात्कृत्य तत्रैव रममाणैः मृत्युञ्जयैः आनन्दमात्रस्वरूपैः ध्यानावस्थितैः भवादृशैः न ज्ञायते कालवेगः। तस्मिन् समये भवता ये पुरुषा अवलोकिताः तेषां 50तमोऽपि पुरुषो न अवलोक्यते। अद्य न तानि स्रोतांसि नदीनां न सा संस्था नगराणां न सा आकृतिः गृहीणां न सा सान्द्रता विपिनानां किमधिकं कथयामो भारतवर्षम् अधुना अन्यादृशम् एव सम्पन्नम् अस्ति। इदम् आकर्ण्य किञ्चित् स्मृत्येव परितो अवलोक्य च योगी जगाद सत्यं न लक्षितो मया समयवेगः। युधिष्ठिरे समये कलितसमाधि अहं वैक्रम समये उदस्थाम् पुनश्च वैक्रम समये समाधिम् आकल्य अस्मिन् दुराचारमये समये अहम् उत्थितोऽस्मि। अहं पुनः गत्वा समाधिमेव कलयिष्यामि किन्तु तावत् संक्षिप्य कथ्यतां का दशा भारतवर्षस्य इति। तत् संश्रुत्य भारतवर्षीय दशा संस्मरण संजात शोको हृदयस्थ प्रसाद संभारोदगिरण श्रमेणेव अतिमन्थरेण स्वरेण मास्म धर्मध्वंस घोषणैः योगीराजस्य धैर्यम् अवधीरय इति कंठं रुन्धतो वाष्पान् विगण्य नेत्रे प्रमृज्य उष्णं निःश्वस्य कातराभ्यामिव नयनाभ्यां परितो अवलोक्य ब्रह्मचारी गुरु प्रवक्तुम् आरभत। भगवन् दम्भोली घटितायं रसना
या दारुण दानव उदंत उदीर्णैः। दानव शब्द है, उदंत शब्द है, उदीर्ण शब्द है। दानवो दानव उदंत उदीर्णैः न दीर्यते। लौहसारमयं हृदयं यत संस्मृत्य यवनान् परसहस्रान् दुराचारान् सतदा न भिद्यते भस्मसाच्च न भवति धिगस्मान् ते अद्यापि जीवामः स्वसीमः विचरामः आत्मन आर्यवंश्याश्च अभिमन्यामहे। आत्मान आर्यवंश्याश्च अभिमन्यामहे। उपक्रमम् अमुम आकर्ण्य अवलोक्य च मुनेरभिम नायमानं हरिद्राद्रवक्षालितम् इव वदनं निपतद्वारि बिन्दूनि नयने अञ्चितरोमकञ्चुकं शरीरं कम्प्यमानम् अधरं भज्यमानं च स्वरम् अवागच्छत्। सकल अनर्थमयः सकल वञ्चनामयः सकल पापमयः सकल उपद्रवमयश्च अयं वृत्तान्तः इति। अतएव तत्स्मरणमात्रेण अपि खिद्यते एष हृदये तन्न अहम एनं निरर्थं जिगलापयिष्यामि न वाचि खेदयिष्यामि। ऊपर खिद्यते एष है, संधि कार्य हुआ है तो आप समझ लेंगे इसको संधि को। खिद्यते एष हृदये तन्न अहम एनं निरर्थं जिगलापयिष्यामि न वाचि खेदयिष्यामि इति च विचिन्त्य मुने विलक्षणो अयं भगवान् सकल कला कलापकलनः सकल कालनः करालः कालः स एव कदाचित् पयः पूरपूरितान्य स एव कदाचित् पयः पूरपूरितानि अकूप स एव कदाचित् पयः पूरपूरितान्य अकूपारतलानि मरूकरोति। सिंह व्याघ्र भल्लूक गंडक भेरु सहस्र व्याप्तानि अरण्यानि जनपदीकरोति। मंदिर प्रासाद हर्म्य श्रृंगाटक चत्वरोद्यान तडाग गोष्ठमयानि नगराणि च काननीकरोति। निरीक्षतां कदाचित् अस्मिन् एव भारते वर्षे याययुकैः राजसूयादि यज्ञाव्ययाजिषत्। कदाचित इहैव वर्ष वात, वहाँ वाता मतलब वातातप, वात शब्द है, आतप शब्द है, दीर्घ संधि होगा। वातातप हिमसहानि तपांसि अतापिसत संप्रति तु मलक्षैः गावो हन्यन्ते वेदा विदीर्यन्ते स्मृत्यः स्मृज्यन्ते मंदिराणि मंदूरीक्रियन्ते सत्यः पात्यन्ते सन्तश्च संताप्यन्ते सर्वं एतन्माहात्म्यं तस्यैव महाकालस्य इति कथं धीरधौरेयोऽपि धैर्यं विधूरयसि। शान्तिम् आकलय अतिसंक्षेपेण कथय यवनराजवृत्तान्तं न जाने किमिति अनावश्यकम् अपि शुश्रूषते मे हृदयम् इति कथित्वा तूष्णीम् अवतस्थे। अथ स मुनिः भगवन् धैर्येण प्रसादेन प्रतापेन तेजसा वीर्येण विक्रमेण शान्त्या श्रिया सौख्येन धर्मेण विद्यया च समम् एव परलोकं सनाथितवती। तत्र भवति वीरविक्रमादित्ये शनैः शनैः पारस्परिक विरोध विशीथलीकृत स्नेहबन्धनेषु राजसु भामिने भ्रुभंग भूरि भाव प्रभाव पराभूत वैभवेषु भट्टेषु स्वार्थ चिंता संतान वितानैकतानेषु अमात्यवर्गेषु प्रशंसा मात्र प्रियेषु प्रभुषु इंद्रस्त्वं वरुणस्त्वं कुबेरस्त्वम् इति। वर्णनामात्रशक्तेषु बुधजनेषु कश्चन गजनीयस्थान निवासी महामदो यौवनः ससेनः प्राविशत् भारतवर्षे। स च प्रजाविलुण्ठ्य मन्दिराणि निपात्य प्रतिमा विभिद्य परशतान् जनांश्च दासीकृत्य शतश उष्ट्रेषु रत्नानि आरोप्य स्वदेशम् अनैषीत्। अनैषीत् क्रियापद है। एवं स ज्ञाता स्वादः पौनः पुण्येन 12 वारम् आगत्य भारतम अलूलुण्ठत। क्रियापद है, भारतम अलूलुण्ठत। तस्मिन् एव च स्वसंरम्भे एकदा गुर्जरदेशचूडायितं सोमनाथ तीर्थमपि धूलीचकार। अद्य तु तत्तीर्थस्य नामापि केनापि न स्मर्यते, परं तत्समये तु लोकोत्तरं तस्य वैभवम् आसीत्। अत्र हि महार्ह वैदूर्य पद्मराग माणिक्य मुक्ता फलादि जटितानि कपाटानि स्तंभान गृहा अवग्रहणिः भित्तिः वल्लभीः विकटानि च निर्मथ्य रत्ननिचयमादाय शतद्वयमण सुवर्ण श्रृंखला अवलंबिनीं
चंच चाक चक्य चकती कृतावलोचक लोचन नीचयां महाघंटां प्रसह्य संगृह्य महादेव मूर्तौ अपि गदाम उदतुतुलत। अथ वीर गृहीतम अखिलम वित्तम पराजिता आर्यसेना वंदे कृता वयं संचितम अमलम यशः इतोपि न साम्यति ते क्रोधः चेद अस्मांस्ताडय मारय छिन्धि भिन्धि पातय मज्जय खण्डय कर्तय ज्वलय किन्तु त्यज इमाम अकिंचित करीं जडां महादेव प्रतिमाम अद्य एवं न स्वीकरोसि तद गृहाण अस्मत्तो अस्मत्तः शब्द है अस्मत्तो अन्यद अपि सुवर्णकोटिद्वयं त्रायस्वम माएनाम मा शब्द है नाम शब्द है वृद्धि कर लीजिएगा माएनाम भगवन मूर्तिम स्प्राक्षि इस भगवान की मूर्ति को मत छुओ माएनाम भगवन मूर्तिम स्प्राक्षि एषाम्रेडम कथयत्सु रुदत्सु पतत्सु विलुंठत्सु प्रणमत्सु च पूजक वर्गेषु। इसके जब अर्थ को बताएंगे और जब व्याख्या पढ़ाएंगे आप लोगों को तो और सुंदर जो है पढ़ाएंगे। नाहम मूर्तिम विक्रामे किंतु भिनद्मि इति संगर्ज जनता याह हाहाकार कलकलम आकर्णयन घोर गदया मूर्तिम अतुत्रुटत गदापात समकालम एव च अनेक अर्बुद पद्म मुद्रा मूल्यानि रत्नानि मूर्तिम अध्यादुच्छलितानि परितो अवाकीर्यन्त स च दग्धमुखः तानि रत्नानि मूर्तिखण्डानि च क्रमेलक पृष्ठेषु आरोप्य सिन्धुनदम् उत्तीर्य स्वकीयां विजयध्वजनीं गजनीं नाम राजधानीं प्राविशत। अथ कालक्रमेण सप्ताशीत्युत्तरसहस्रतमे वैक्रमाब्दे सशोकं सकष्टं च प्राणान् त्यक्तवती महामदे घोरदेशवासी कश्चित् शहाबुद्दीन् नाम प्रथमं गजनीदेशम् आक्रम्य महामदकुलं धर्मराजलोका अध्वनीनं विधाय सर्वाः प्रजाश्च पशुमारं मारयित्वा तद रुधिर आर्द्र मृदा घोर देशे बहून् गृहान् निर्माय चतुरङ्गिण्याः अनेकिन्याः भारतवर्षं प्रविश्य शीतलशोणितानि अपि असयन् 50 उत्तर 1200 अब्दे दिल्लीम् अवश्यां बभूव। ततो दिल्लीश्वरं पृथ्वीराजं कानकुब्जेश्वरं जयचंद्रं च पारस्परिक विरोधज्वरग्रस्तं विस्मृतिं राजनीतिं। ततो दिल्लीश्वरं पृथ्वीराजं कानकुब्जेश्वरं जयचंद्रं च पारस्परिक विरोधज्वरग्रस्तं विस्मृतं राजनीतिं भारतवर्ष दुर्भाग्यायमाणम् आकल्य अनायासेन उभावपि विशस्य वाराणसी पर्यन्तम् अखण्डमण्डलम् अकण्टकम् अकीटकिट्टं महारत्नम् इव महाराज्यम् अङ्गीचकार। तेन वाराणस्यामपि बहवो अस्थिगिरयः प्रचीताः रिङ्गतरङ्गभङ्गा गङ्गापि शोणितशोणाशोणीकृता परसहस्राणि च देवमन्दिराणि भूमि सात्कृतानि स एव प्राधान्येन भारते यवन राज्याङ्कुर आरोपको अभूत्। तस्यैव च कश्चित् कृतदासः कुतुबुद्दीन नाम प्रथम भारत सम्राट संजातः। तम आरभ्य अद्यावधिः राक्षसा एव राज्यम् अकारसुः दानवाः एव च दीनान् अदीदलन् अभूत। केवलम् अक्बर शाह नामा यद्यपि गूढ़शत्रु भारतवर्षस्य तथापि शान्तिप्रियो विद्वत्प्रियश्च अस्यैव प्रपौत्रो मूर्तिम् अदीव कलियुगं गृहीत विग्रह इव च अधर्मः आलमगिरोपाधिधारी आलमगीर नाम की उपाधि से है ना आलमगिरोपाधिधारी औरंगजेब संप्रति दिल्ली वल्लभतां कलंकयति। तस्यैव पताकाः केकयेषु मत्स्येषु मगधेषु अंगेषु बंगेषु कलिंगेषु च दोधूयन्ते। केवलं दक्षिणदेशे अधुना अपि अस्य परिपूर्णोऽनाधिकारः संवृत्तः। दक्षिणदेशो हि पर्वतबहुलो अस्ति अरण्यानि असंकुलश्चास्ति इति चिर उद्वेगेनापि
न अयं शकन् महाराष्ट्रकेसरिणः हस्तयितुं साम्प्रतम् अस्य एव आत्मीयो दक्षिणदेशशासकत्वेन शास्ति खान नामा प्रेष्यति इति श्रूयते। महाराष्ट्रदेशरत्नं यमनुशोणित पिपासा कुलकृपाणः वीरता सीमन्तिनी सीमंत सुंदर सांद्र सिंदूरदान दे दीप्यमान दोरदंडः मुकुटमणिर्महाराष्ट्राणां भूषणभट्टानां निधृनीतीनां कुलभवनं कौशलानां पारावारा परमोत्साहानां कश्चन प्रातः स्मरणीय स्वधर्मा आग्रह ग्रह ग्रहीलः शिव इव धृतावतारः शिववीरश्चास्मिन् पुण्यनगरान्नेदीयस्यैव सिंहदुर्गे ससेनो निवसति। विजयपुराधीश्वरेण साम्प्रतम् अस्य प्रवृद्धं वैरं कार्यं वा साधेयं देहं वा पातेयम् इत्यस्य सारगर्भा महती प्रतिज्ञा। सतीनां सतां त्रैवर्णिकस्य आर्यकुलस्य धर्मस्य भारतवर्षस्य च आशासन्तानवितानस्य अयम् एव आश्रयः इयम् एव वर्तमाना दशा भारतवर्षस्य किमधिकं विनिवेदयामो योगबला अवगत सकलगोपतं वृत्तान्तेषु योगिराजेषु इति कथयित्वा वीरराम तदा कर्ण विविध भाव भंग भासुर वदनो योगिराजो मुनिराजं तत्सहचरांश्च निपुणं निरीक्ष्य तेषाम् अपि शिववीराङ्गतरङ्गताम् अधिकृत्य मुनिवेशव्याजेन स्वधर्मरक्षा व्रतिनश्चोररीकृत्य विजयतां शिववीरः सिद्ध्यन्तु भवतां मनोरथा इति मन्दं व्याहारसीत्। अथ किमपि पीपृक्षिषामि इति शनैः अभिधाय बद्धकरसम्पुटे सोत्कण्ठे जटिलमुनौ अवगतं यवनयुद्धे विजय एव दैवाद आपदग्रस्तोऽपि च सखि सहायेन आत्मानम् उद्धरिष्यति इति सम्भाडितम्। मुनिश्च गृहीतम् इति उदीर्य पुनः किञ्चित् विचार एव स्मृत्येव च दीर्घम् उष्णं निःश्वस्य रोरुध्यमानैः अपि किञ्चित् उदगतैः बाष्पबिन्दुभिः आकुल नयनो भगवन् प्रायो दुर्लभो युष्मादृक्षाणां साक्षात्कार इत्य अपरा अपि परीक्षा आख्यादयति माम् इति न्यवेदीत स च आम उरीकृत्य जीवति च सुखेन एव आस्ते इति उदतीतरत् अथ तम कदा द्रक्ष्यामि इति पुनः पृष्टवती। तद्विवाह समये द्रक्ष्यसि इत्यभिधाय बहूनि सान्त्वना वचनानि च गम्भीरस्वरेण उक्त्वा सपदि उपत्यकां गण्डशैलान् अधित्यकां चा आरुह्य पुनः तस्मिन् एव पर्वतकन्दरे तपस्तप्तुं जगाम। ततः शनैः शनैः निर्यातेषु अपरिचितजनेषु संवृत्ते च निर्मक्षिके मुनिः गौरवटुम् आहूय विजयपुराधीश आज्ञया शिववीरेण च योद्धुं ससेनं प्रस्थितस्य अफजलखानस्य विषये यावत् किमपि प्रष्टुम् ईयेष तावत् पादचारध्वनिम् इव कस्यापि अश्रौषीत्। तम् अवधार्य अन्यमनस्के इव मुनौ गौरवटुम् अपि तेनैव ध्वनिना कर्णयोः आकृष्ट इव समुत्थाय निपुणं परितो निरीक्ष्य पर्यट्य को अयम् इति च साम्रेणं व्याहृत्य कनकम् अपि अनवलोक्य पुनः निवृत्य मन्ये मार्जारः कोऽपि इति मन्दं गुरवे निवेद्य पुनस्तथैव उपविवेश। मुनिश्च मास्म कश्चित् इतरः श्रौषीत इति सशङ्कः क्षणं विरम्य पुनः उपन्यस्तुम् आरेभे। वत्स गौरसिंहः अहम् अत्यन्तं तुष्यामि त्वयि यत् त्वम् एकाकी अफजलखानस्य त्रीनस्वान् तेन दासीकृतान् पञ्चब्राह्मणतनयान्श्च मोचयित्वा आनीतवान् असीति। कथं न भवेह ईदृशः कुलम् एव ईदृशं राजपुत्रदेशीयक्षत्रियाणां। तावत् पुनः अश्रूयत मर्मरः पादक्षेपश्च। ततो विरम्य मुनिः स्वम् उत्थाय प्रोच्चं शिलापीठम् एकम् आरोह्य निपुणतया परितः पश्यन् अपि कारणं किमपि न अवलोकयामास चरणाक्षेपशब्दस्य। अतः पुनः एकतानेन निपुणं निरीक्ष्यमाणेन गौरसिंहेन दृष्टं यत् कुटीरनिकटस्थ निष्कुटककदलीकुटे द्वित्रास्तरो अतितरां कम्पन्ते इति। तदेव संशयस्थानम् इत्यङ्गुल्या निर्दिश्य कुटीरबलिके गोपयित्वा स्थापितानामसीनामेकम् आकृष्य रिक्तहस्तेन एव मुनिना पृष्ठतो अनुगम्यमानः कपोलतलविलम्बमानान् चक्षुश्चुम्बिनः कुटिलकचान् वामकराङ्गुलिभिः अपसारयन् मुनिवेशोऽपि किञ्चित् कोपकषायितनयनः करकम्पितकृपाकृपणकृपाणो महादेवम्
अरे राधयिषु तपस्विवेशो अर्जुन इव शान्तवीर रसद्वेष्णातः सपदि समागतवान् निकटे अपश्यत् च लता प्रतान वितान वेष्टित रंभास्तंभ त्रितयस्य मध्ये नीलवस्त्रखंड वेष्टित मूर्धानम हरितकंचुकम श्याम वसनानद्ध कटितट करवो रा राधो वसनम काकासनेन उपविष्टम रंभालवाललग्नाधो मुख खड्गतसरु न्यस्त विपर्यस्त हस्तयुगलम लसुन गंधिभिः निःश्वासैः कदली किसलयानि मलिनयन्तं नवांकुरित समश्रुश्रेणिक्षलेन कन्यका अपहरण पंक कलंक कलंकित आननम पंक कलंक कलंकित आननम विंशति वर्ष कल्पम नव यमन युवकम विंशति वर्ष कल्पम यमन युवकम ततः परस्परम चाक्षुषे संपन्ने दृष्टो अहम इति निश्चित्य उत्प्लुत्य कोशात् कृपाणम आकृष्य युयुत्सु सोऽपि सुखम अवतस्थे ततस्ततोः एवं संजाताः परस्परम आलापाः गौरसिंह कुतोरे यमन कुलकलंकः यमन युवक बोला आह वयम अपि कुत इति प्रष्टव्याः भारतीय कंदरी कंदरेषु अपि वयम विचरामः श्रृंगलांगूल विहीनानां हिंदू पद व्यवहार्याणां च युष्माद्रक्षाणां पशूनां आखेट क्रीडया रमामहे। गौरसिंह बोलते हैं गौरसिंह सक्रोधम विहस्य क्रोध के साथ थोड़ा हंस करके बिहस्य वयम अपि तु स्वांगगत सत्ववृत्तया शिवस्य गणा अत्रैव निवसामः तत्सु प्रभातम अद्य स्वयं एव त्वं दीर्घदाव दहने पतंगायितो असि। यवन युवक बोल रहा है अरे रे वाचाल ह्ययः रात्रौ युष्मत्कुटीरे रुदितिं समायातां ब्राह्मणतनयां सपदि प्रयक्षत तत् कदाचिद्दया जीवितोऽपि त्यजेयम् अन्यथा मदसि भुजंगिन्याः दंष्टाक्षणात् कथावशेषाः संवर्त्स्यथ। कलकलम एतम आकर्ण श्याम बटुः अपि कन्यका कलकलम एतम आकर्ण श्याम बटुः अपि कन्या समीपाद उत्थाय दृष्ट्वा च हन्तुम एतम यमनवराकं पर्याप्तो अयं गौरसिंह इति मास्म गमद अन्योपि कश्चित् कन्यकाम् अपजिहीर्षुः इति वलीकाद एकं विकट खड्गम् आकृष्य तसरौ गृहीत्वा कन्यकां रक्षन् तद अध्यूषित कुटीर निकट एव तस्थौ। गौरसिंहस्तु कुटीरान्तः कन्यका अस्ति सा च यवनवध व्यसनिनी मयि जीवति न शक्या द्रष्टुम् अपि किं नाम प्रष्टुं यद यावत् तव कवोष्णशोणित त्रिषित एव चन्द्रहासो न चलति तावत् कुर्दनं वा उत्फालं वा यद चिकीर्षे तद विधेहि इत्युक्त्वा व्यालीढमर्यादया सज्जः समतिष्ठत्। ततो गौरसिंह दक्षिणान् वामांश्च परसतान् कृपाणमार्गान् अङ्गीकृतवतः दिनकरकरस्पर्श चतुर्मुणीकृत चाकचक्यैः चञ्च चन्द्रहास चमत्कारैः चक्षुंसि मुष्णतः यवन युवक हतकस्य केनापि अनुपलक्षितोद्योगः अकस्माद् एव स्वासिना कलित क्लेद संजात स्वेद जल जालम विशिथिल कचकुल मालम भग्न भ्रू भयानक भालम शिरश्चिच्छेद सिर को काट डाला शिरश्चिच्छेद भ्रू भयानक भालम शिरश्चिच्छेद अथ मुनि अपि दाडिम कुसुम आस्तरण छन्नायाम इव गाढ़ रुधिर दिग्धायां ज्वलद अंगार चितायाम इव वसुधायां शयानं वियुज्यमान भारत भुवम अलिंगंतम इव निर्जीवी भवद अंगबंधन चालन परम शोणित संघात व्याजेनान्तः स्थित रजो राशिम इव उदगिरंतम कलित सायंतन घनाडंबर विभ्रमं सतत ताम्रचूड़ भक्षण पातकेन एव ताम्रीकृतं छिन्न कंधरम यवन हतकम अवलोक्य सहर्षं ससाधुवादम सरोमोद गमं च गौरसिंहम आश्लिष्य भ्रूभंगमात्रा आज्ञप्तेन भृत्येन मृतक कंचुक कटिबंधोष्णादिकम् अन्विष्य आनीतं पत्रम एकम आदाय सगणः स्वकुटीरं प्रविवेश। अंबिकादत्त व्यास विरचित शिवराज विजय संपूर्णः। हरिओम, शुभ संध्या, शुभरात्रि। पुनः अगले चरण में वाचन श्रृंखला में उपस्थित रहूँगा। तब तक के लिए हरिओम।